श्री आदित्यस्तोत्रम् ॐ अस्यादित्यहृदयस्त्रोतस्य अगस्त्यऋषिः अनुष्टुप्छन्दः आदित्ये हृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धो सर्वत्र जयसिद्धो च विनियोगः ॐ ततो युद्धपरिश्रान्तं शमरे चिन्तया रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतेश्च समागम्य दिष्टुमभ्यागतो रणम् उपगम्या ब्रवीद्रामं गस्त्यो भगवानस्तदा राम राम महाबाहो श्लोगुह्यं सनातनं येन सर्वा शमरे विजयिष्ये आदित्यहृदयं पूर्णं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रलासनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मीमन्तं समुदीयन्तम् देवासुरनमस्कृतं पूजयश्च विवसवन्तं भास्वरं भुवनेश्वरं शर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभीस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्य पितरो वसः साध्या अश्विनो मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः ॐ आदित्यः सविता सूर्यः खगः पूषा गभीस्तमान् सुवर्णसदृशो भानुर् हिरण्यरेताधिवाकरः हरिदश्वः सहस्रार्चिः सप्तशप्तिर्मरीचिमान् शब्त तिमिरोन्मथनः शम्भोस्त्वष्टा मातण्डकोऽशुभान् हिरण्यगर्भः शिशिरः स्तपनो हस्कारो रविः अग्निगर्भोदिते पुत्रः शङ्कशिशिरनासनः वोमनातस्तमो भेदि ऋगि यजुस्सामपारगः धनवृष्टिरपामित्रो विद्यवीतिपलवङ्गमः आतपीमण्डलीमृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभदोद्भवः नक्षत्रग्रहताराणां मधीपो विश्वभावनः तेजसामपि तेजस्वी दवादशात्मननमस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमः स्तुते ब्रह्मे साञ्चुतेशाय सुराय आदित्यवरचसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामिकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकचाक्षिणे नाशयत्येष वेभूतं तमेष सृजति प्रभुः पायत्यशेतपत्येष वर्षत्येष गभस्तिभिः एषं सुप्तेषु जागरति भूते परिनिष्ठितः एष चेवाग्निहोत्रं च फलं चेवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूणां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एतमात्मत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः नावसीदति राघवः पूजयस्य वेनमेकाग्रो देवदेवं जगत्पतिम् एततं त्रिगुणतं जप्ता युद्धेषु विजयस्यति अस्मिन् षडे महाबाहो रावणं तं एव एवमुक्ता ततो गस्त्यो जगामस्यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मान् आदित्यं प्रेक्ष्यं जप्त्वेदं परमहर्षमवाप्तवान् तिराचम्यशुचिरभुत्वा धनुराधाय वीर्यवान्